अथाष्टाशीतितमः सर्गः। तच्छ्रुत्वा निपुणम् सर्वम् भरतः सह मन्त्रिभिः इङ्गुदीमूलमागम्य रामशय्यामवैक्षत। अब्रवीज्जननीः सर्वा इह तस्य महात्मनः शर्वरीशयिता भूमाविदमस्य विमर्दितम् महाराजकुलीनेन महाभागेन धीमता जातो दशरथेनोर्व्याम् न रामः स्वप्तुमर्हति अजिनोत्तरसंस्तीर्णे वरास्तरणसञ्चये शयित्वा पुरुषव्याघ्रः कथम् शेते महीतले प्रासादाग्रविमानेषु वलभीषु च सर्वदा हैमराजतभौमेषु वरास्तरणशालिषु पुष्पसञ्चयचित्रेषु चन्दनागुरुगन्धिषु पाण्डुराभ्रप्रकाशेषु शुकसङ्घरुतेषु च प्रासादवरवर्येषु शीतवत्सु सुगन्धिषु उषित्वा मेरुकल्पेषु कृतकाञ्चनभित्तिषु गीतवादित्रनिर्घोषैर्वराभरणनिस्वनैः मृदङ्गवरशब्दैश्च सततम् प्रतिबोधितः बन्दिभिर्वन्दितः काले बहुभिः सूतमागधैः गाथाभिरनुरूपाभिस्तुतिभिश्च परन्तपः अश्रद्धेयमिदम् लोके न सत्यम् प्रतिभाति मा मुह्यते खलु मे भावः स्वप्नोऽयमिति मे मतिः न नूनम् दैवतम् किञ्चित् कालेन बलवत्तरम् यत्र दाशरथी रामो भूमावेवमशेतसः यस्मिन् विदेहराजस्य सुता च प्रियदर्शना दयिता शयिता भूमौ स्नुषा दशरथस्य च इयम् शय्या मम भ्रातुरिदमावर्तितम् शुभम् स्थण्डिले कठिने सर्वम् गात्रैर्व्यमृदितम् तृणम् मन्ये साभरणा सुप्ता सीतास्मिन् शयने शुभा तत्र तत्र हि दृश्यन्ते सक्ताः कनकबिन्दवः उत्तरीयमिहासक्तम् सुव्यक्तम् सीतया तदा तथा ह्येते प्रकाशन्ते सक्ताः कौशेयतन्तवः मन्ये भर्तुः सुखाशय्या येन बाला तपस्विनी सुकुमारी सती दुःखम् न विजानाति मैथिली हाहतोऽस्मि नृशंसोऽस्मि यत्स भार्यः कृते मम ईदृशीम् राघवः शय्यामधिशेते ह्यनाथवत् सार्वभौमकुले जातः सर्वलोकसुखावहः सर्वप्रियकरस्त्यक्त्वा राज्यम् प्रियमनुत्तमम् कथमिन्दीवरश्यामो रक्ताक्षः प्रियदर्शनः सुखभागेन दुःखार्हः शयितो भुवि राघवः धन्यः खलु महाभागो लक्ष्मणः शुभलक्षणः भ्रातरम् विषमे काले यो राममनुवर्तते सिद्धार्था खलु वैदेही पतिम् यानुगता वनम् वयम् संशयिताः सर्वे हीनास्तेन महात्मना अकर्णधारा पृथिवी शून्येव प्रतिभाति मे गते दशरथे स्वर्गम् रामे चारण्यमाश्रिते न च प्रार्थयते कश्चिन्मनसापि वसुन्धराम् वने निवसतस्तस्य बाहुवीर्याभिरक्षिता शून्यसंवरणा रक्षामयन्त्रितहयद्विपाम् अनावृतपुरद्वाराम् राजधानीमरक्षिताम् अप्रहृष्टबलाम् शून्याम् विषमस्थाननावृताम् शत्रवो नाभिमन्यन्ते भक्ष्यान् विषकृतानि वा अद्य प्रभृति भूमौ तु शयिष्येऽहम् तृणेषु वा फलमूलाशनो नित्यम् जटाचीराणि धारयन् तस्याहमुत्तरम् कालम् निवत्स्यामि सुखम् वने तत्प्रतिश्रुतमार्यस्य नैव मिथ्या भविष्यति वसन्तम् भ्रातुरर्थाय शत्रुघ्नो मानुवत्स्यति लक्ष्मणेन सहायोध्यामार्यो मे पालयिष्यति अभिषेक्ष्यन्ति काकुत्स्थमयोध्यायाम् द्विजातयः अपि मे देवताः कुर्युरिमम् सत्यम् मनोरथम् प्रसाद्यमानः शिरसा मया स्वयम् बहुप्रकारम् यदि न प्रपत्स्यते ततोऽनुवत्स्यामि चिराय राघवम् वनेचरम् नार्हति मामुपेक्षितुम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 88तमः सर्गः।